अस्याम् ईपीजी पाठशालायां भवतां समेषां स्वागतम्। मम नाम डॉक्टर रामानुज उपाध्यायः। साम्प्रतमहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे वेदविभागे सहायकाचार्यः अस्मि। अद्य भवद्भिः साकम् ईशावास्योपनिषत् इति विषयम् अवलम्ब्य काचित् चर्चा क्रियते। तत्रादौ ईशावास्योपनिषदः कश्चन परिचयविशेषः एवमस्ति। भवन्तो विज्ञाः जानन्त्येव यत् वेदानां कियन् महत्त्वम्। वेदानां महत्त्वम् उररीकुर्वता आचार्यसायणेन ऐतरेयब्राह्मणे उक्तम्। अनादिनिधनानित्या वागुत्सृष्टा स्वयंभुवा आदौ वेदमयी दिव्या यतः सर्वाः प्रवृत्तयः। अनेनैव वचनेन वेदानाम् अपौरुषेयत्वं नित्यत्वं च सहजतया सिद्ध्यति। साहित्यिकदृष्ट्या विचार्यमाणे वेदानां चत्वारः पक्षाः मत्पुरतः समायान्ति। संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषच्च। एतेषु विभागेषु अद्य उपनिषद्विषये एव किञ्चिदुच्यते। तत्र प्रस्तावनाक्रमे एवं वक्तुं शक्यते यत् प्राधान्येन 10 उपनिषदां व्याख्या भगवता शङ्कराचार्येण कृता। एतासाम् उपनिषदां परिगणनाक्रमे आद्यत्वेन इयम् उपनिषत् प्रसिद्धा अस्ति। यथा ईशकेनकठप्रश्न मुण्डमाण्डुक्यतित्तिरिः ऐतिरेयञ्च छान्दोग्यं बृहदारण्यकं तथा। अत एव विषयेऽस्मिन् किञ्चिदुच्यते। इयम् उपनिषत् शुक्लयजुर्वेदस्य माध्यन्दिनसंहितायाः 40तमः अध्यायरूपेण प्राप्यते। तत्र आदौ इदं विचार्यते यत् उपनिषत्शब्दस्य कोऽर्थः। यतोहि उपनिषत्शब्दस्य ज्ञानं विना इयम् उपनिषत् कथमस्ति, अस्याः कियन् महत्त्वम् एतत् विज्ञातुं नैव शक्यते। अतः उपनिषत्शब्दस्य सामान्येन अयमेव अर्थः यत् अनेन ज्ञानेन उपनिषदां ज्ञानेन या च अविद्या अस्ति सा नश्यति, ब्रह्मणः बोधो जायते, मोक्षप्राप्तिर्भवति इत्यादि। अथ च 4 पुरुषार्थाः प्रसिद्धाः। तेषु पुरुषार्थेषु धर्ममोक्षयोः प्राप्तिः आभिः उपनिषद्भिरेव कर्तुं शक्यते। अर्थात् एतासां ज्ञानेनैव मोक्षोपलब्धिः, ईश्वरप्राप्तिः, ब्रह्मणो वा प्राप्तिः कर्तुं शक्यते। ब्रह्मसत्यं, जगन्मिथ्या इत्यादिविषयकं ज्ञानम् अनेनैव सम्प्राप्यते। तेन उपनिषदां महत्त्वम् अत्यधिकम् अस्ति। पराविद्यारूपेणापि शास्त्रेषु आसाम् उपनिषदां चर्चा गोचरी भवति। पुनरत्र जिज्ञासते यत् पराविद्यायाः किं स्वरूपम्। मुण्डकोपनिषदि इदमागतमस्ति। 2 विद्ये वेदितव्ये परा अपरा चैव। तत्र अपरा विद्यारूपेण वेदानां वेदाङ्गानां च गणना, अथ च उपनिषदां गणना पराविद्यारूपेण तस्मिन् क्रमे आचार्यैः एवम् उल्लिखितं यत् अनेन
यया तदक्षरम् अधिगम्यते तदेव पराविद्यायाः स्वरूपम्। अथ च आसु उपनिषत्सु ब्रह्मणस्वरूपम् अयं जीवः, इदं जगत्, इयं माया इत्यादि आध्यात्मिक रहस्य विद्यानां प्रतिपादनं वर्तते। तेन आध्यात्मिकदृष्ट्यापि आसाम् उपनिषदां महत्त्वं वरीवर्ति। एवं प्रकारेण आसाम् उपनिषदाम् अध्ययनं सर्वैः अस्माभिः कर्तुं शक्यते। इयम् उपनिषत् दशोपनिषत्सु आद्यत्वेन प्रसिद्धा, तथा आचार्यशङ्करपादैः उक्तम् ईशकेन कठप्रश्न मुण्डमाण्डुक्यतित्तिरिः ऐतरेयञ्च छान्दोग्यं बृहदारण्यकं तथा। अस्याः अपरमपि वैशिष्ट्यं यदियं संहितायाः अंशभूता अन्याश्च ब्राह्मणभागानाम् आरण्यकभागानाञ्च अंशभूताः सन्ति। शुक्लयजुर्वेदीयमाध्यन्दिनसंहितायां 40 अध्यायाः विलसन्ति। तत्र इयम् अन्तिमाध्यायरूपा, अर्थात् माध्यन्दिनसंहितायाः 40तमः अध्यायः एव ईशोपनिषदिति अवगन्तव्यम्। अस्याः ईशावास्यमिदं सर्वम् इति मन्त्रेण प्रारम्भः भवति। तेन अस्याः नाम ईशोपनिषदिति। अत्र 17 मन्त्राः सन्ति, यत्र ज्ञानकर्मणोः समुच्चयः प्रतिपादितः अस्ति। इयम् उपनिषत् कर्मसन्न्यासस्य पक्षपातिनी नास्ति, अपितु यावज्जीवं निष्कामकर्मभावेन कर्मसम्पादनस्य उपदेशं प्रददाति। अस्यां ब्रह्मणः स्वरूपवर्णनप्रसङ्गेन विद्या अविद्या सम्भूति असम्भूत्यादिसंज्ञाशब्दानां रहस्या अपि वर्णिताः सन्ति। एवं संक्षेपेण अस्याः परिचयं प्रदाय महत्त्वविषये किमप्युच्यते। प्रथमं च इदं महत्त्वं यत् सर्वासु उपनिषत्सु इयम् उपनिषत् प्रधानतां भजते। द्वितीयं च महत्त्वम् इदमस्ति यत् आचार्यशङ्करपादैः अस्या एव व्याख्यानम् आदौ कृतम्। अथ च यानि उपनिषदां नामानि तैः परिगणितानि तासु अपि इयं प्रथमा अस्ति। यथा ईशकेन कठप्रश्न इत्यादि वचनेषु अस्याः प्राथम्यं सर्वतोधिकं भाति। अत्र स्थितानां मन्त्राणां दध्यङ्गाथर्वण ऋषिः स चायं ऋषिः स्वपुत्रं शिष्यं वा शिक्षयन्नाह। कीदृशं शिष्यं माह अत्र जिज्ञासते। तत्र उक्तं गर्भाधानादिभिः संस्कारैः संस्कृतम् अधीतवेदम् उत्पादितपुत्रम् अपापं निःस्पृहं यमनियमवन्तम् अतिथिपूजापनीतकिल्बिषं मुमुक्षमुपसन्नं यादृशं शिष्यम् उपदिशति। न तु सामान्यशिष्यम्। अनेन अस्या अध्ययनाधिकारित्वम् अपि अत्र द्योतितं भवति। एतेषां मन्त्राणां कर्मसु विनियोगः नास्ति। अत्र देवता आत्मा अस्ति। तिस्रो अनुष्टुभः इति भाष्यावलोकनेन ज्ञायते। तत्र प्रथमद्वितीयमन्त्रयोः पाठः प्रस्तूयते। अनन्तरञ्च अनयोः मन्त्रयोः अन्वयः अपि करिष्यते। तदनन्तरञ्च संस्कृतव्याख्यापि प्रस्तूयते। तत्र आदौ मूलपाठः। ईशावास्यमिदं सर्वं यत्किञ्च जगत्याञ्जगतेन त्यक्तेन भुञ्जीथा मा गृधः कस्य स्युद्धनं कुर्वन्नेवेह कर्माणि जिजीविषेत् क्षतज्ञुस्समाः एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे। आदौ अनयोः मन्त्रयोः अन्वयः क्रियते। तत्र प्रथमः मन्त्रः ईशा इदं सर्वं वास्यं किञ्च यत् जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः मा गृधः धनं कस्य स्वित् अथवा कस्य स्विद्धनं मा गृधः। द्वितीये मन्त्रे इह संसारे कर्माणि कुर्वन्नेव शतं समाः जिजीविषेत् त्वयि एवं इतः अन्यथा नास्ति एवं कर्म नरे न लिप्यते। अनयोः मन्त्रयोः व्याख्या क्रियते। मन्त्रेऽस्मिन् भगवतो वेदस्य अयमुपदेशः यत् इदं सर्वं जगत् ईश्वरेण आच्छादितं। यतो हि
ईशिता परमेश्वरः सर्वजन्तूनाम् आत्मा सन् सर्वम् ईष्टे तेन स्वेन आत्मना इदं प्रत्यक्षतो दृश्यमानं सर्वं वास्यं जगत्यां लोकत्रये जगत् जंगमादिकं जडचैतन्यं सर्वम् ईशावास्यमस्ति। तेन त्यक्तेन त्यक्तस्वामिभावेन भोगम् अनुभवेहि। गृधः इत्यस्य अर्थः लोभः। लोभो नैव कर्तव्यः। यदिदं मम धनमस्ति ममेदं धियं त्यज इत्यर्थः। धनं कस्यापि नास्ति, यतः धनानि अत्रैव विहाय जनाः मरणानन्तरं गच्छन्ति। धनानि तु अत्रैव तिष्ठन्ति। स्वीये धनेपि ममेदम् इति बुद्धिः नैव कार्या। पुनरन्येषां धनानां का कथा। अतः परधनविषये स्वीये वा स्यात् लोभः ममेदमिति बुद्धिः नैव कर्तव्या इत्यर्थः इति प्रथममन्त्रस्य सारः। द्वितीयमन्त्रस्य अर्थः अस्मिन् संसारे अग्निहोत्रादीनि निष्कामानि कर्माणि कुर्वन्नेव शतं समाः शतवर्षपर्यन्तं जीवितुम् इच्छेः। अत्र शतं समाः शब्दस्य इदं तात्पर्यं यत् यावत् आयुः पर्यवसानम् इत्यर्थः। एवं त्यागभावेन निष्कामकर्मानुष्ठानेन त्वयि नरे कर्म न लिप्यते। अत्र जिज्ञासा जायते, कर्मणः फलेन अवश्यं भाव्यं कथं मुक्तिः? एतस्य समाधाने आचार्याणाम् अयं संकेतः यत् परमात्मप्रीत्यर्थम् एव निष्कामकर्मानुष्ठानं कार्यं, न तत्र फलबुद्धिः कर्तव्या। एवं कृते सति पापपुण्ययोः किमपि फलं तस्मिन् नरे न लिप्यते। तथा च उक्तं गीतायां ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। अपि च अधः प्रोक्तं गीतोक्तवचनमपि प्रमाणभूतम् अस्ति। ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। इदानीं तृतीयचतुर्थमन्त्रयोः पाठः प्रस्तूयते। असुर्या नाम ते लोकाः अन्धेन तमसावृताः तांस्ते प्रेत्यापि गच्छन्ति ये के चात्महनो जनाः। द्वितीयः मन्त्रः। अपरो मन्त्रः अनेजदेकं मनसो जवीयो नैनद्देवा आप्नुमन् पूर्वमर्षत् तद्धावतो न्यानत्येति तिष्ठत् तस्मिन्नपो मातरिश्वा दधाति। अनयोः मन्त्रयोः अन्वयः क्रियते। ये के च आत्महनः जनाः ते प्रेत्य तान् लोकान् अपि गच्छन्ति। ये लोकाः असुर्यानाम् अन्धेन तमसावृताः भवन्ति। यद् ब्रह्म अनेजत् एकं मनसो जवीयः देवाः एनं न आप्नुवन् पूर्वमर्षत् तद्धावतः अन्यान् एति तिष्ठत् मातरिश्वा तस्मिन् अपः दधाति। यथाक्रमम् अनयोः मन्त्रयोः व्याख्या प्रस्तूयते। ये च जनाः काम्यकर्माण्येव कुर्वन्ति फलप्राप्तिकामनया, अर्थात् केवलं लौकिकाभ्युदयार्थमेव कर्माणि कुर्वन्ति, न तु आत्मसाक्षात्कारकरणे प्रवृत्तिः तेषां। ते च जना आत्मघातिनो भवन्ति, अर्थात् मूर्खा एव ते सन्ति। विद्यमानस्य अजरामरस्य आत्मनः अविद्यादोषेण तिरस्करणात् आत्महन्तारः एव एते सन्ति। यादृशा जनाः प्रेत्य मरणानन्तरं देहं त्यक्त्वा तान् लोकान् प्राप्नुवन्ति, अर्थात् नानायोनिषु गच्छन्ति इत्यर्थः। ते च लोकाः कथं सन्ति इति प्रश्ने ये च असुर्याः नाम, अर्थात् असुषु प्राणेषु रमन्ति इति असुराः प्राणपोषणपरा एव जनाः तत्र निवसन्ति। अथ च अन्धेन अज्ञानेन आवृताः आच्छादिताः ते च लोकाः। अस्य इदं तात्पर्यं यत् अनात्मज्ञाः पुनर्जायन्ते म्रियन्ते च। अत्र गीतोक्तवचनमपि प्रमाणभूतमस्ति। आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम्। अनेन इदं सिद्धं भवति यज्जीवने निष्कामभावनया एव कर्माणि आचरन् आत्मज्ञाने प्रयत्नः करणीयः। अपरो मन्त्रः यद्ब्रह्म अनेजत् अचलम् अच्युतञ्च अस्ति सदैकरूपमस्ति एकम् अद्वितीयं सर्वभूतेषु विज्ञानघनरूपेण। इदञ्च ब्रह्म मनसो जवीयः मनसः
संकल्पलक्षणादपि जवीयः अत्यन्तं वेगवान् इत्यर्थः। अत्र एकस्मिन् काले इदं ब्रह्म अनेजत् अचलम् अच्युतञ्च अस्ति। पुनः अस्मिन्नेव मन्त्रे तद्ब्रह्म मनसो जवीयः इति कश्चन तादृशः विरोधः प्रतीयते। तर्हि इत्यत्र आचार्याणां कः आशयः इति ब्रवीमि। एतस्य समाधानम् इत्थम् अस्ति। तद्ब्रह्म निरुपाधित्वेन अनेजत् अच्युतम् अस्ति। उपाधित्वेन संकल्पविकल्परूपान्तःकरणस्य उपाधेः जविष्ठम् इति आचार्याणां संकेतः प्राप्यते। देवाः द्योतनात्मकश्चक्षुरादीन्द्रियाणि एनत् प्रकृतमात्मतत्त्वं न प्राप्तवन्तः। चक्षुरादिभ्यो मनोजवीयः। अतो मनोव्यापारे व्यवहितत्वात् आत्मनः आभासमात्रमपि देवानां गोचरो न भवतीत्यर्थः। यत्पूर्वमर्षत् तच्च पूर्वतः एव तत्र आसीत् इति तात्पर्यम्। वेगवन् मनसोऽपि प्रथममेव गच्छत् अनादिनिधनत्वात् तद्धावतः अन्यान् अत्येति। यदात्मतत्त्वं धावतो द्रुतं गच्छतः अन्यान् मनोवागिन्द्रियादीन् आत्मविलक्षणान् अतीत्य गच्छति। तिष्ठत् अविचलभावेन स्थितं तदात्मतत्त्वं मनोवागादिगतिशीलतत्त्वानामपि पराजयं करोति। तस्मिन् सत्यामेव मातरिश्वा वायुः तस्मिन् नित्यचैतन्यस्वभावे आत्मतत्त्वे सति अपः कर्माणि धारयति। अर्थात् सोऽपि वायुः प्राणिनां चेष्टालक्षणानि अग्निरविमेघादीनां ज्वलनदहनप्रकाशाभिवर्षणादीनि च कर्माणि यस्मिन् ब्रह्मणि सत्त्वे धारयति। अतएव गीतायाम् उक्तं यो मामजमनादिञ्च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते। विचार्यते कथं भवद्भिः गीतायाः वचनं प्रमाणभूतत्वेन विवेच्यते। तत्र इदमप्यवधेयं यत् गीता अपि उपनिषद्भूता। अतएव अध्यायान्ते गीतासूपनिषत्सु इति प्रोक्तमस्ति। तेनात्र मया गीतायाः अपि वचनं प्रमाणत्वेन प्रस्तुतम्। अग्रेपि प्रस्तोष्यते। अस्तु, पञ्चमषष्ठमन्त्रयोः पाठः। तदेजति तन्नैजति तद्दूरे तदवन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः। अपरो मन्त्रः। यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजगुप्सते। अनयोः मन्त्रयोः अन्वयः क्रियते। तत् ब्रह्म एजति तत् न एजति। तद्ब्रह्म दूरे तद् उ अन्तिके अस्य सर्वस्य अन्तः। तद्ब्रह्म अस्य सर्वस्य अन्तः। तदेव ब्रह्म बाह्यतः। द्वितीयमन्त्रस्य। यस्तु सर्वाणि भूतानि आत्मनि एव अनुपश्यति सर्वभूतेषु च आत्मानं ततः न विचिकित्सति। प्रथममन्त्रस्य व्याख्या क्रियते। रहस्यं सकृत् उक्तं चित्ते न आयाति, अतः पूर्वोक्तमन्त्रोक्तमपि अर्थः पुनः उच्यते। तत् प्रकृत आत्मतत्त्वम् एजति चलति एज्रि कंपने। तदेव च न स्वतो चलति, अर्थात् अचलमेव सत् मूढदृष्ट्या चलतीव प्रतीयते। अत्र एवमपि वक्तुं शक्यते यत् तद्ब्रह्म सर्वजन्तुरूपेण जङ्गमरूपेण वा स्थितं सत् कंपते क्रियावत् भवति। तदेव च स्थावररूपेण न चलति। आत्मतत्त्वं तु जङ्गमस्थावरादिषु सर्वेषु तिष्ठति। तेन अयमप्यर्थः उचित एव। तदेव आदित्यनक्षत्रादिरूपेण स्थितत्वात् दूरे। तदेव धरादिरूपत्वात् अन्तिके समीपे अस्ति। सर्वं खल्विदं ब्रह्म इति श्रुत्या इदमेव विवेचितमस्ति। अस्य सर्वस्य नामरूपक्रियात्मकजगतः अन्तः आभ्यन्तरे तदेव। अस्य सर्वस्य बाह्यतः बहिरपि तदेव ब्रह्म विद्यते। अतएव गीतायाम् उक्तं बहिरन्तश्च भूतानामचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं चान्तिके च तत्। अपि च
सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। आभ्यां श्लोकाभ्यां तद्ब्रह्मणः अत्र उपनिषदुक्त सर्वे गुणाः प्रतीयन्ते। अस्तु, यस्तु मुमुक्षुः सर्वाणि भूतानि अव्यक्तादीनि चेतनाचेतनानि स्वात्मनि एव अनुपश्यति, अर्थात सर्वेऽपि प्राणिनः मयि एव स्थिताः सन्ति, मय्येव सर्वभूतानि स्थितानि सन्ति, न मद्व्यतिरिक्तानि इति पश्यति। अपि च सर्वभूतेषु च आत्मानम् अवस्थितं पश्यति। ततः स च पुरुषः न च विचिकित्सति, अर्थात न संशेति। अस्य इदं तात्पर्यं यत् आत्मनः अन्यत् पश्यतः सर्वः सन्देहो भवति। आत्मानमेव अत्यन्तं शुद्धं निरन्तरं पश्यतो न सन्देहावकाशः इति भावः। गीतायाः वचनम् अपि अत्रानुकूलतां भजते। तद्यथा सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। यो मां पश्यति सर्वत्र सर्वञ्च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। सप्तमाष्टममन्त्रयोः पाठः इदानीं प्रस्तूयते। मूलमन्त्रपाठः। यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहः कः शोक एकत्वमनुपश्यतः। सपर्यगाच्छुक्रमकायमव्रणम् अस्नाविरं शुद्धमपापविद्धं कविर्मनीषी परिभूः स्वयंभूः याथा तथ्यतोऽर्थान् व्यदधाच्छाश्वतीभ्यः समाभ्यः। अनयोः मन्त्रयोः अन्वयः क्रियते। यस्मिन् अवस्थाविशेषे विजानतः पुरुषस्य सर्वाणि भूतानि आत्मा एव अभूत् तत्र तस्याम् अवस्थायाम् एकत्वं पश्यतः को मोहः कः शोकः, अर्थात शोकमोहयोर्नाशो जायते। स आत्मज्ञः शुक्रम् अकायम् अव्रणम् अस्नाविरं शुद्धम् अपापविद्धम् इति ब्रह्म पर्यगात् प्राप्नोति इत्यर्थः। स च उपासकः शाश्वतीभ्यः समाभ्यः कविः मनीषी परिभूः स्वयंभूः पूर्वोक्तं विशिष्टं ब्रह्म प्राप्नोति। मंत्रस्य व्याख्या। यस्मिन् अवस्थाविशेषे सर्वाणि भूतानि चेतनाचेतनानि आत्मा एव अभूत् इति विजानतः पुरुषस्य अनुभवे तस्याम् अवस्थायाम् एकत्वं विशुद्धम् आत्मैकत्वं पश्यतः जानतः को मोहः कश्च शोकः, अर्थात शोकस्य स्थानमेव नास्ति। शोकस्य सर्वथा अभावो जायते, मोहस्य सर्वथा अभावो जायते। अविद्याकार्ययोः शोकमोहयोः असंभवात् सकारणस्य संसारस्य अत्यन्तम् उच्छेदो जायते इति आचार्याणां तात्पर्यम्। गीतायामपि उक्तमस्ति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। स आत्मज्ञः शुक्रं शुद्धम् अकायम् नकायः शरीरं यस्य तत् अकायत्वात् अव्रणम् अक्षतम् इत्यर्थः। अस्नाविरं न विद्यन्ते स्नावाः शिरा यत्र तद् अस्नाविरं स्नायुरहितं शुद्धम् अप्राकृतः दिव्यसच्चिदानन्दस्वरूपः अपापविद्धं शुभाशुभकर्म संपृक्तशून्यम् अथवा न पापैर्विद्धं क्लेशकर्म विपाकाशयी अस्पृष्टम्। अतएव ईश्वरलक्षणं योगशास्त्रे क्लेशकर्म विपाकाशयीदपरामृष्टपुरुषविशेषस्य ईश्वरः इति कृतमस्ति। अस्यैव संकेतः अत्र प्रदत्तः। ईदृशं ब्रह्म आत्मज्ञः प्रतिपद्यते प्राप्नोति इत्यर्थः। यस्य ईदृशः उपासकः स शाश्वतीभ्यः समाभ्यः निरन्तरम् अनन्तवर्षेभ्यः यथा स्वरूपम् अर्थान् व्यदधात् विहितवान्। स कीदृशः कविः क्रान्तदर्शी मनीषी मेधावी परिभूः सर्वतो भवतीति परिभूः स्वयं भवतीति स्वयंभूः ब्रह्मरूपेण भविता। एवं प्रकारेण मन्त्रस्यास्य तात्पर्यम् इदमस्ति यत् यः सर्वत्र सर्वेषु वस्तुषु परमात्मानं पश्यति जानाति स आत्मज्ञः
मंत्रोक्त अकायादि विशेषणैः विशिष्टं ब्रह्म प्राप्नोति। यश्च ईश्वरः ब्रह्म वा शाश्वतीभ्यः समाभ्यः अनन्तवर्षेभ्यः प्राणिनां तत्तत् कर्मानुसारेण समस्त पदार्थानां रचनां विभागञ्च कृतवान् इत्यर्थः। नवमदशममन्त्रयोः पाठः। अन्धं तमः प्रविशन्ति ये असम्भूतिमुपासते ततो भूय इव ते तमो य सम्भूत्यां रताः। अन्यदेवाहुः सम्भवा दन्यदाहुरसम्भवात् इति शुश्रुमधीराणां ये नस्तत् विचचक्षिरे। अनयोः मन्त्रयोः यथाक्रमम् अन्वयः प्रस्तूयते। ये असम्भूतिम् उपासते ते अन्धं तमः प्रविशन्ति, ये सम्भूत्यां रताः ते ततोपि भूय इव। द्वितीय मंत्रस्य अन्वयः संभवात् अन्यद् एव आहुः असंभवात् अन्यद् एव आहुः इति धीराणां वचः शुश्रुम ये नः तद्विचचक्षिरे। अनयोः मन्त्रयोः व्याख्या क्रियते। ये नराः असम्भूतिम् उपासते, असम्भूतिम् इति शब्दस्य कोऽभिप्रायः असम्भवम् उपासते। असम्भव इत्यस्य इदं तात्पर्यं यत् मृतस्य पुनः सम्भवो नास्ति, अतः शरीरान्ते अस्माकं मुक्तिरेव इति वदन्ति। यथा बौद्धाः ते अन्धं तमः अज्ञानलक्षणं प्रविशन्ति, अर्थात् पुनर्जन्म ये च न स्वीकुर्वन्ति ते अन्धं तमः प्रविशन्ति। ये उच सम्भूत्यामेव रताः, सम्भवति अस्या इति सम्भूतिः, आत्मा तत्रैव आसक्ताः, कर्मपराङ्मुखाः, स्वबुद्धिलाघवम् अजानाना आत्मज्ञानमात्ररताः, आत्मैव अस्ति नान्यत् कर्मादीनि कर्मकाण्डपराङ्मुखाः ये च सन्ति ते ततो भूय इव गच्छन्ति। कर्मकाण्ड ज्ञानकाण्डयोः सम्बन्धो नास्ति इति अभिप्रायवन्तः ते नराः ततः अन्धात् तमसो भूय इव ते बहुतरं तमः अज्ञानलक्षणं प्रविशन्ति। अतः मन्त्रेऽस्मिन् ज्ञानकाण्ड कर्मकाण्डयोः समुच्चयः प्रतिपादितः। अस्य इदं तात्पर्यं यत् मनुष्यैः कर्मज्ञानयोरेव आश्रयः ग्रहणीयः, यतो हि शरीरयात्रापि च ते न प्रसिद्धेत कर्मणः इति गीतोक्तवचनेन जीवनयात्रा संवाहनार्थम् अग्निहोत्रादिकर्माणि अपि अनिवार्यरूपेण आवश्यकानि सन्ति। मुक्त्यर्थञ्च ज्ञानस्यापि आवश्यकता अस्ति, अतः सुधीजनेभ्यः ज्ञानकर्मणोः समन्वयं सम्पाद्य जीवनयात्रा सम्पादनीया इत्यर्थः। द्वितीयमन्त्रस्य व्याख्या। अत्र सम्भवशब्दः सम्भूतिपर्यायः, स च पराप्रकृत्युपासनापरः, तस्मात् सम्भवात् किमपि विलक्षणम् अणिमादिभोगरूपं फलम् आहुः इति धीराः कथयन्ति। असम्भवात् अव्याकृतप्रकृतेः क्षरायाः उपासनातः सांसारिकं निकृष्टयोनिप्रापकं भोगरूपं फलम् अन्यत् इति धीराणां वचः विदुषां वचः वयं श्रुतवन्तः। ये धीराः अस्माकं तत्पूर्वोक्तं सम्भूत्य सम्भूत्युपासनाफलं विचचक्षिरे व्याख्यातवन्तः। 11-12 मन्त्रयोः पाठः प्रस्तूयते। सम्भूतिञ्च विनाशञ्च यस्तद्वेदो भयं सः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते। अन्धं तमः प्रविशन्ति ये अविद्यामुपासते ततो भूय इव ते तमो य विद्यायां रताः। अनयोः मन्त्रयोः इदानीम् अन्वयः क्रियते। तत्र आदौ प्रथममन्त्रस्य यः सम्भूतिञ्च विनाशञ्च तत् उभयं सः वेद स च पुरुषः विनाशेन मृत्युं तीर्त्वा सम्भूत्या अमृतम् अश्नुते। ये च अविद्याम् उपासते ते अन्धं तमः प्रविशन्ति ततः भूय इव ते विद्यायां ये च रताः। अनयोः मन्त्रयोः यथाक्रमं व्याख्या क्रियते। सम्भूतिं ब्रह्म। सम्भूतिं ब्रह्म कथं? सर्वजगत्सम्भवैकहेतुं परं ब्रह्म विनाशधर्मकं शरीरं तदुभयं यो योगी
सः एकीभूतं वेद जानाति, अर्थात देह भिन्नोहम देहीवासे कर्मवशात् इति ज्ञात्वा शरीरेण ज्ञानोत्पत्तिकराणि निष्काम कर्माणि करोति स विनाशेन विनाशिना शरीरेण मृत्युं तीर्त्वा अंतःकरणशुद्धिं सम्पाद्य सम्भूत्या आत्मज्ञानेन अमृतम् अश्नुते मुक्तिं प्राप्नोति इत्यर्थः। अपरे मंत्रे ये तु कर्मनिष्ठाः कर्म कुर्वन्तः एव जिजीविषन्ति तान् प्रति उच्यते। ये जनाः अविद्याम् अग्निहोत्रादिलक्षणां केवलाम् उपासते, अर्थात स्वर्गार्थमेव कर्माणि अनुतिष्ठन्ति, ते अदर्शनात्मकं तमः अज्ञानं प्रविशन्ति, संसार परंपराम् अनुभवन्ति इति तात्पर्यम्। ततः बहुतरमेव तमः ते प्रविशन्ति ये च आत्मज्ञाने एव रताः, अर्थात कर्माणि हित्वा आत्मज्ञानं प्राप्तुं प्रयतमानाः सर्वत्र दृश्यन्ते। यद्यपि आत्मज्ञानकरणे अंतःकरणशुद्धिः आवश्यकी, अंतःकरणशुद्धिश्च कर्माणि अग्निहोत्रादि कर्माणि विना नैव भवितुं शक्यते। अग्निहोत्रादिकर्मणाम् अंतःकरणशुद्धिरेव फलं, शुद्धान्तःकरणे एव ज्ञानोदयः भवति इति सिद्धान्तः। अतः कर्माणि कुर्वन्नेव आत्मज्ञाने प्रयत्नः कर्तव्यः इति मन्त्रस्य तात्पर्यम्। त्रयोदश-चतुर्दश-मन्त्रयोः पाठः। अन्यदेवाहुर्विद्याया अन्यदाहुरविद्यायाः इति शुश्रुमधीराणां येनस्तत् विचचक्षिरे विद्याञ्चाविद्याञ्च यस्तद्वेदो भयं सः अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते। अनयोः मन्त्रयोः अन्वयः क्रियते। विद्यायाः फलम् अन्यदेव आहुः, अविद्यायाश्चापि फलम् अन्यद् एव आहुः इति धीराणां वचः शुश्रुम ये नः तद्विचचक्षिरे। विचचक्षिरे इत्यस्य अभिप्रायः व्याख्यातवन्तः। अपरो मन्त्रः। यः विद्याम् अविद्याञ्च यदुभयं सः वेद जानाति अविद्यया मृत्युं तीर्त्वा विद्यया अमृतम् अश्नुते। अनयोः मन्त्रयोः व्याख्या क्रियते यथाक्रमम्। अत्र विद्यापदेन ब्रह्मज्ञानं गृह्यते, अविद्यापदेन कर्मणः बोधो जायते। तेन विद्यायाः आत्मज्ञानस्य फलम् अमृतरूपम्, अविद्यायाः कर्मणश्च फलं पितृलोकरूपम् इति आचार्याः आहुः। कर्मणा पितृलोको विद्यया देवलोकः। ये धीराः धीमन्तः आचार्याः असमभ्यं ज्ञानं कर्म च व्याख्यातवन्तः इत्येवं धीराणां वचः शुश्रुम श्रुतवन्तः। अपरे मन्त्रे तत्र विद्यां देवताज्ञानम् अविद्यां कर्म च तदुभयं विद्या अविद्यारूपद्वयं यः पुरुषः एकीकृत्य जानाति, अर्थात इदं द्वयमपि पुरुषेण अवश्यम् अनुष्ठेयं, ज्ञान कर्म च। स च पुरुषः अविद्यया अग्निहोत्रादिकर्मणा मृत्युं तीर्त्वा अंतःशुद्ध्या कृतकृत्यो भूत्वा विद्यया ज्ञानेन च देवतात्मभावम् अमृतं प्राप्नोति इत्यर्थः। अनन्तरञ्च पंचदश-षोडशमन्त्रयोः पाठः प्रस्तूयते। वायुरनिलममृतमथेदं भस्मान्तगुशरीरम् ॐ क्रतोस्मर क्लिबे स्मर कृतगुस्मर अग्नेनयसुपथाराय अस्मान् विश्वानि देव वयुनानि विद्वान् योध्यसमज्जुहुराणमेनो भूयिष्ठान्ते नम उक्तिं विधेम। अनयोः मन्त्रयोः अन्वयः क्रियते। वायुः अमृतम् अनिलं प्रतिपद्यताम्, अथ इदं शरीरं भस्मान्तम् ॐ क्रतो स्मर क्लिबे स्मर कृतं स्मर। हे देव अग्ने अस्मान् राये सुपथानय विश्वानि वयुनानि विद्वान् जुहुराणम् एनः अस्मत् युयोधि ते भूयिष्ठां नम उक्तिं विधेम। अनयोः मन्त्रयोः व्याख्या क्रियते। अथ कृतोपासनो योगी अंतकाले प्रार्थयते इदानीं मम वायुः प्राणः सप्तदशात्मकलिङ्गरूपः अधिदैवतरूपम् अमृतं
सूत्रात्मानम् अनिलं वायुं प्रतिपद्यताम्। इदं स्थूलं शरीरम् अग्नौ हूतं सत् भस्मान्तं भस्मरूपं भवेत्। ओम इति ब्रह्मणः प्रतिमा नाम। हे ओम ब्रह्म हे क्रतो संकल्पात्मक प्रभो स्मर। यन्मम स्मर्तव्यं तस् अयं कालः प्रत्युपस्थितः। यस्त्वं ब्रह्मचर्ये गार्हपत्ये च मया परिचरितः तत्स्मर लोकः। तस्मै स्मर। कल्पते भोगाय इति क्लिप् मया अस्य अयं लोको दातव्यः तस्मै लोकाय स्मर। कृतं स्मर यन्मया बाल्यप्रभृति अनुष्ठितं कर्म तच्च स्मर इति भावः। हे देव हे अग्ने अस्मान् राये मुक्तिलक्षणाय धनाय सुपथा शोभनेन मार्गेण देवयानेन नय। अर्थात पुनर्गमनागमनवर्जितेन शोभनेन पथा कर्मफलभोगाय अस्मान् नय। सर्वाणि कर्माणि जानन् कुटिलं प्रतिबन्धकम् एनः पापम् अस्मत्तः सकाशात् युयोधि पृथक् कुरु नाशय इत्यर्थः। ततो विशुद्धा वयं ते तुभ्यं भूयिष्ठा नम उक्तिं नमस्कारवचनं विधेम कुर्याम। नमस्कारवचनेन त्वां परिचरेम इति तात्पर्यम्। अन्तिमोऽयं मन्त्रः 17 मन्त्रः। हिरण्मयेन पात्रेण सत्यस्यापिहितं मुखं योऽसावादित्ये पुरुषः सोऽसा वहम्। मन्त्रस्यास्य अन्वयः क्रियते। हिरण्मयेन पात्रेण सत्यस्य मुखम् अपिहितं। यः असौ आदित्ये पुरुषः स असौ अहम्। ओम खं ब्रह्म। अस्य मन्त्रस्य व्याख्या क्रियते। हिरण्मयं ज्योतिर्मयं यत्र पात्रं। पात्र शब्दस्य किं तात्पर्यं? तत्र आचार्य महीधरेण उक्तं पिबन्ति यत्र स्थिता रश्मयः रसान् इति पात्रं मण्डलं। तेन तेजोरूपमण्डलेन शरीरम् अपिहितम् आच्छादितं वर्तते। तथापि यः असौ प्रत्यक्षः आदित्ये रविमण्डले पुरुषः पुरुषेणाद्वा समण्डलस्थः पुरुषः असौ प्रत्यक्षः स अहमस्मि। ओम खं ब्रह्म। अस्य इदं तात्पर्यं यत् ओंकारस्य जपं कुर्वन्नेव ब्रह्मध्यानं कुर्यात्। ब्रह्ममण्डले यत् अस्ति तदेव अहमिति अभेदेन भावनां विदधन् इतः मर्त्यलोकात् प्रस्थानं कुर्यात् इति शम्। ईशावास्योपनिषदः सारांशविषये किञ्चिदुच्यते। अत्र 17 मन्त्राः सन्ति। माध्यन्दिनशाखानुसारेण तत्र समेषां मन्त्राणाम् अन्वयः, पदपाठः, संस्कृतव्याख्या च यथायथं मया अत्र प्रस्तुता। अत्यन्तं सारल्येन मन्त्राणाम् अर्थः मया अत्र प्रस्तुतः। अन्वयः साम्प्रतं केषुचित् ग्रन्थेषु नोपलभ्यते, परञ्च आचार्याणाम् आशयपुरस्सरं मन्त्राणाम् अन्वयः मया यथा बुद्धिवैभवम् अन्वयः कृतः। एवमेव अत्यन्तं भाष्यम् अवलोक्य तेषां समेषाम् आचार्याणां भाष्यम् अवलोक्य यथा बुद्धि बलेन अत्यन्तं सरलया गिरा अत्र व्याख्या मया प्रस्तुता। अनेनैव पत्रमिदं सम्पन्नताम् एति। धन्यवादः। नमस्कारः।